श्रीमद्भागवतमहापुराणं प्रथमस्कन्धः अथ सप्तमोऽध्यायः முதல் ஸ்கந்தம் ஏழாவது அத்தியாயம். அஸ்வத்தாமா திரௌபதி புத்திரர்களை வதைத்தல், அர்ஜுனன் அவனது செருக்கை அடக்குதல். शौनक उवाच निर्गते नारदे सूत भगवान् पादरायणः श्रुतवांस्तदभिप्रेतं ततः किम् अकरोत् विभुः. सूत उवाच ब्रह्मनद्यां सरस्वत्यामाश्रमः पश्चिमे तटे शम्याप्रास इति प्रोक्तः ऋषीणां सत्रवर्धनः. तस्मिन् स्व आश्रमे व्यासो बदरीषण्डमण्डिते उपस्पृश्य प्रणिदध्यौ मनस्वयं. भक्तियोगेन मनसि सम्यक् प्रणिहिते मले अपश्यत् पुरुषं पूर्वं मायां च तदपाश्रयां यया सम्मोहितो जीव आत्मानं त्रिगुणात्मकं परोऽपि मनुतेनर्थं तत्कृतं चाभिपद्यते. अनर्थोपशमं साक्षात् भक्तियोगमधोक्षजे लोकस्याजानतो विद्वांश्चक्रे सात्वतसंहितां यस्यां वै श्रूयमानायां कृष्णे परमपुरुषे भक्तिरुत्पद्यते पुंसः शोकमोहभयापहा. संहितां भागवतीं कृत्वानुक्रम्य चात्मजं शुकमध्यापयामास निवृत्तिनिरतं मुनिः. शौनक उवाच स वै निवृत्तिनिरतः सर्वत्रोपेक्षको मुनिः कस्य वा बृहतीमेताम् आत्मा रामः समभ्यसत्. सूत उवाच आत्मा रामाश्च मुनयो निर्ग्रन्था अप्युरुक्रमे कुर्वन्त्यहैतुकीं भक्तिम् इत्थं भूतगुणो हरिः. हरेर्गुणाक्षिप्तमतिः भगवान् पादरायणिः. अध्यगान्महदाख्यानं नित्यं विष्णुजनप्रियः परीक्षितोऽथ राजर्षेः जन्मकर्मविलापनं. संस्थां च पाण्डुपुत्राणां वक्ष्ये कृष्णकथोदयं यदा मृधे कौरवसृञ्जयानां वीरेष्वथो वीरगतिं गतेषु वृकोदराविद्धगदाभिमर्श भग्नोरुदण्डे धृतराष्ट्रपुत्रे भर्तुप्रियं द्रौणीरिति स्म पश्यन् कृष्णासुतानां स्वपतां शिरांसि उपाहरद्विप्रियमेव तस्य तत् जुगुप्सितं कर्म विगर्हयन्ति. माता शिशूनां निधनं सुतानां निशम्य घोरं परितप्यमाना तदा रुदद्बाष्पकलाकुलाक्षी तां सान्त्वयन्नाह किरीटमाली. तदा शुचस्ते प्रमृजामि भद्रे यद्ब्रह्मबन्धो शिर आततायिनः गाण्डीवमुक्तैर्विशिखैरुपाहरे त्वा आक्रम्य यत्स्नास्यसि दग्धपुत्रा. इति प्रियां वल्गुविचित्रजल्पैः ससान्त्वयित्वाच्युतमित्रसूतः
अन्वाद्रवद्दंसित उग्रधन्वा कपिध्वजो गुरुपुत्रं रथेन तमापदन्तं स विलक्ष्य दूरात् कुमारहोद्विग्नमनारथेन पराद्रवत्प्राणपरिप्सुरुर्व्यां यावद्गमं रुद्र भयात् यथार्कः यदा शरणमात्मानम् ऐक्षतश्रान्तवाजिनम् अस्त्रं ब्रह्मशिरो मेने आत्मत्राणं द्विजात्मजः अथोपस्पृश्य सलिलं सन्दधे तत्समाहितः अजानन्नुपसंहारं प्राणकृच्छ्र उपस्थिते ततः प्रादुष्कृतं तेजः प्रचण्डं सर्वतो दिशं प्राणापदमभिप्रेक्ष्य विष्णुं जिष्णुरुवाचः अर्जुन उवाच कृष्ण कृष्ण महाबाहो भक्तानाम् अभयङ्कर त्वमेको दह्यमानानाम् अपवर्कोऽसि संसृतेः त्वमाद्यः पुरुषः साक्षात् ईश्वरः प्रकृतेः परः मायां व्युदस्य चिच्छक्त्या कैवल्ये स्थित आत्मनि स एव जीवलोकस्य मायामोहितचेतसः विदत्से स्वेन वीर्येण श्रेयो धर्मादिलक्षणं तथायं चावतारस्ते भुवो भारजिगीर्षया स्वानां चानन्यभावानाम् अनुध्यानाय चासकृत् किमिदं स्वित्कुतो वेति देवदेव न वेद्म्यहं सर्वतोमुखमायाति तेजः परमदारुणं श्रीभगवानुवाच वेत्तेदं द्रोणपुत्रस्य ब्राह्मम् अस्त्रं प्रदर्शितं नैवासौ वेद संहारं प्राणपाद उपस्थिते न ह्यस्यान्यतमं किञ्चित् अस्त्रं प्रत्यवकर्षणं जह्यस्त्रतेज उन्नद्धम् अस्त्रज्ञो ह्यस्त्रतेजसा श्रुत उवाच श्रुत्वा भगवता प्रोक्तं फाल्गुनः परवीरः स्पृष्ट्वापस्तं परिक्रम्य ब्राह्मं ब्राह्माय सन्ददे संहत्यान्योन्यमुभयोः तेजसी शरसंवृते आवृत्य रोदसी खं च ववृधातेर्कवह्निवत् दृष्ट्वास्त्रतेजस्तु तयोः त्रीन् लोकान् प्रदहन्महत् दह्यमानाः प्रजाः सर्वाः सांवर्तकममं सत प्रजोपप्लवमालक्ष्य लोकव्यतिकरं च तं मतं च वासुदेवस्य संजहारार्जुनोद्वयं तत आसाद्य तरसा दारुणं गौतमीसुतं बबन्धामर्षतां राक्षः पशुं वृषणया यथा शिबिराय निनीशन्तं दाम्ना बद्ध्वा रिपुं बलात् प्राहार्जुनं प्रकुपितो भगवान् अम्बुजेक्षणः मैनं पातार्हसि त्रातुं ब्रह्मबन्धुमिमं जहि योऽसावनागसः सुप्तान् अवदीन्निशिबालकान् मत्तं प्रमत्तमुन्मत्तं सुप्तं
गुप्तं बालं स्त्रियं जडं प्रपन्नं विरदं भीतं न रिपुं हन्ति धर्मवेत् स्वप्राणान् यः परप्राणैः प्रपुष्णाद्यगृणः खलः तद्वदस्तस्य हि श्रेयः यद्दोषात् याद्यधः पुमान् प्रतिश्रुतं च भवता पाञ्चाल्यै शृण्वतो मम आहरिष्ये शिरस्तस्य यस्ते मानिनि पुत्रः तदसौ वध्यतां पाप आततायात्मबन्धुः भर्तुश्च विप्रियं वीर कृतवान् कुलपांसनः एवं परीक्षता धर्मं पार्थः कृष्णेन चोदितः नैच्छद् हन्तुं गुरुसुतं यद्यप्यात्महनं महान् अथोपेत्य स्वशिबिरं गोविन्दप्रियसारथिः न्यवेदयत्तं प्रियायै शोचन्त्या आत्मजान्हतान् तथाहृतं पशुवत्पाशबद्धम् अवाङ्मुखं कर्म जुगुप्सितेन निरीक्ष्य कृष्णापकृतं गुरोः सुतं वामस्वभावा कृपया ननाम च उवाच चासहन्त्यस्य बन्धनानयनं सति मुच्यतामेष ब्राह्मणो नितरां गुरुः सरहस्यो धनुर्वेदः सविसर्गोपसंयमः अस्त्रग्रामश्च भवता शिक्षितो यदनुग्रहात् स एष भगवान् द्रोणः प्रजारूपेण वर्तते तस्यात्मनोर्धं पत्न्यास्ते नान्वगात् वीरसुकृपी तद्धर्मज्ञमहाभाग भवद्भिर्गौरवं कुलं वृजिनं नार्हति प्राप्तुं पूज्यं वन्द्यमभीक्ष्णशः मारोदिदस्य जननी गौतमीपतिदेवता यथाहमृतवत्सार्था रोदिम्यश्रुमुखी मुहुः यैः कोपितं ब्रह्मकुलं राजन्यैरजितात्मभिः तत्कुलं प्रदहत्याशु सानुबन्धं शुचार्पितं सूत उवाच धर्म्यं न्यायं सकरुणं निर्व्यलीकं समं महत् राजा धर्मसुतो राज्ञ्याः प्रत्यनन्दत्वचो द्विजाः नकुलः सहदेवश्च युयुधानो धनञ्जयः भगवान् देवकीपुत्रो ये चान्ये याश्च योषितः तत्राहामर्षितो भीमः तस्य श्रेयान्वधः स्मृतः न भर्तुर्नात्मनश्चार्थे योऽहन् सुप्ताञ्जिषून् वृथा निशम्य भीमगतितं द्रौपद्याश्च चतुर्भुजः आलोक्य वदनं सख्युः इदमाह हसन्निव श्रीकृष्ण उवाच ब्रह्मबन्धुर्न हन्तव्य आततायीवधार्हणः मयैवोभयमां नातं परिपाह्यनुशासनम् कुरु प्रतिश्रुतं सत्यं यत्तत्सान्त्वयता प्रियां प्रियं च भीमसेनस्य पाञ्चाल्या मह्यमेव च सूत उवाच अर्जुनः सहसाज्ञाय हरेर्हार्दमथासिना मणिं जहार मूर्धन्यं द्विजस्य सह मूर्धजं विमुच्य रशनाबद्धं बालहत्याहतप्रभं
तेजसा मणिना हीनं शिबिरान्निरयापयत् वपनं द्रविणादानं स्थानानिर्यापनं तथा एष हि ब्रह्मबन्धूनां वधो नान्योऽस्ति दैहिकः पुत्रशोकातुराः सर्वे पाण्डवाः सह कृष्णया स्वानामृतानां यत्कृत्यं चक्रुर्निर्हरणादिकम् ते श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे द्रौणिनिग्रहो नाम सप्तमोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरण गोविन्द गोविन्द। ॐ श्रीकृष्णार्पणमस्तु। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।